नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। यात इषु शिवतमा शिवं बभूव ते धनुः। शिवा शरव्याय तव तया नो रुद्रमृडय। या ते रुद्र शिवा तनूरघोरा पापकाशिनी। तया नस्तनुवाशन्तमय गिरिशन्ताभिचाकशी। यामिषुं गिरिशन्तहस्ते बिभर्षस्तवे शिवां गिरिकृतां कुरु माहि गुंसीः पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्छावदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत्। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक्। अहिगुस्य सर्वाः जम्बयन् सर्वास्य यातु धान्यः। असौ यस्ताम्रो अरुणौत बभ्रुः सुमङ्गलः। ये चेमागुं रुद्र अभितो दिक्षु श्रिता सहस्रशो वैशागुं हेडयीमहे। असौ यो वसर्पति नीलग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नुदाहार्यः। उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे। अतो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोरात्नियोज्याम्। यास्य ते हस्त इषवः पराता भगवो वप। अवतत्य धनुस्वगं सहस्राक्षशतेषु ते। निशीर्य शल्यानां मुखा शिवो नः सुमना भव। विज्यन्तनुः कपर्दिनो विशल्यो बाणवागुम्बुत। अनेसन्नः शेषव आघुरस्य निषङ्गतिः। या ते हेतिर्मीडुष्टमहस्ते बभूव ते धनुः। तयास्मान् विश्वतस्वमयक्ष्मया परिभुज। नमस्ते अस्त्वायुधायानातताय धृष्णवे। उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अतो यैषु दिस्तवारे अस्मन्निदेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ हर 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 ॐ। नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्घाय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय चालाभ्याय च नमः शष्पाय च फेम्याय च नमः सिकत्याय च प्रवाह्याय च। ॐ अग्ना विष्णु सजोषसे मा वर्धन्तु वां गिरः। दुम्नैर्वाजेभिरागतम्। वाजस्य मे प्रसवस्य मे प्रयतिस्य मे प्रसितिस्य मे धीतिस्य मे क्रतुस्य मे स्वरस्य मे श्लोकस्य मे श्रावस्य मे श्रुतिस्य मे ज्योतिस्य मे सुवस्य मे प्राणस्य मे पानस्य मे व्यानस्य मे सुश्च मे चित्तं च महाधीतं च मे वाच्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मवोजस्य मे सहस्य महायुच्च मे जरा च महात्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे सानि च मे परोगुंसि च मे शरीराणि च मे ज्येष्ठं च माधिपत्यं च मे मन्युस्य मे भामस्य मे मश्च मे मश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वश्मा च मे द्रागुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगस्य मे धनं च मे वशश्च मे द्विषी च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपदं च वृद्धं च मरुद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शं च मे मयश्च मे प्रियं च मे नु कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगस्य मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूच्च मे प्रशुश्च मे सीरं च मे लयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुगं च मे शयनं च मे शोषा च मे सुदिनं च मे ऊक् च मे सुनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च मे औद्भिद्दं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मेनं च मे क्षुश्च मे व्रीहायश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे त्रपुश्च मे श्यामं च मे लोहं च मेऽग्निश्च मापश्च मे विरुधश्च मवोषधयश्च मे कृष्णपच्यं च मे कृष्णपच्यं च मे ग्राम्याश्च मे पशवहारण्यास्य यज्ञेन कल्पन्ता वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे धश्च मयेमश्च म इतिश्च मे गतिश्च मे। अग्निश्च म इन्द्रस्य मे सोमश्च म इन्द्रस्य मे सविता च म इन्द्रस्य मे सरस्वती च म इन्द्रस्य मे पूषा च म इन्द्रस्य मे बृहस्पतिश्च म इन्द्रस्य मे मित्रश्च म इन्द्रस्य मे वरुणश्च म इन्द्रस्य मे त्वष्टा च म इन्द्रस्य मे धाता च म इन्द्रस्य मे विष्णुश्च म इन्द्रस्य मे श्विनौ च म इन्द्रस्य मे मरुतश्च म इन्द्रस्य मे विश्वे च मे देवा इन्द्रस्य मे पृथिवी च म इन्द्रस्य मे अन्तरिक्षं च म इन्द्रस्य मे द्यौश्च म इन्द्रस्य मे दिशश्च म इन्द्रस्य मे मूर्धा च म इन्द्रस्य मे प्रजापतिश्च म इन्द्रस्य मे अगुंशुस्य मे रश्मिस्य मे दाभ्यस्य मे अधिपतिश्च म उपागुंशुस्य मे अन्तर्यामस्य म ऐन्द्रवायवस्य मे मैत्रावरुणस्य म आश्विनस्य मे प्रतिप्रस्थानस्य मे शुक्रस्य मे मन्दी च म आग्रयणस्य मे वैश्वदेवस्य मे ध्रुवस्य मे वैश्वानरस्य म ऋतुग्रहस्य मे तिग्राह्यास्य म ऐन्द्राग्नस्य मे वैश्वदेवस्य मे मरुत्वतीयास्य मे माहेन्द्रस्य म आदित्यस्य मे सावित्रस्य मे सारस्वतस्य मे पौष्णस्य मे पाप्निवतस्य मे हारियोजनस्य मे हिद्मस्य मे बर्हिस्य मे वेदिस्य। ॐ निधनपतये नमः। निधनपदान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। शर्वाय नमः। शर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत् सोमस्य सूर्यस्य सर्वलिङ्गं स्थापयति पाणिमन्त्रं पवित्रं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाथि भवे भवस्भवां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद आयतनवान् भवति। अपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेद योऽपामायतनं वेद आयतनवान् भवति। वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति। आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योऽपामायतनं वेद आयतनवान् भवति। असो वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद आयतनवान् भवति। आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेद योऽपामायतनं वेद आयतनवान् भवति। चन्द्रमा वा अपामायतनम् आयतनवान् भवति यच्चन्द्रमस आयतनं वेद आयतनवान् भवति। आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योऽपामायतनं वेद आयतनवान् भवति। नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति। आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योऽपामायतनं वेद आयतनवान् भवति। पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति। आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योऽपामायतनं वेद आयतनवान् भवति। संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति। आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनावं प्रतिष्ठितं वेद प्रत्येव तिष्ठति। ॐ राजाधिराजाय प्रसन्यसायिने नमो वयं वै श्रवणाय कुर्महे। समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु। कुबेराय वैश्रवणाय महाराजाय नमः।